स्वाहिं गणपतये। ओं भूर्भुवस्वरुणाय स्वाहिं वरुणानि। भूर्भुवस्वादित्यादि नवग्रहेभ्यः नवग्रहेभ्यः। भूर्भुवस्वेन्द्रादि दशदिगपाणेभ्यः दशदिगपाणेभ्यः। भूर्भुवस्व ग्रामदेवती स्वायं ग्रामदेवताभि तवसार्थिदेवतेभ्यः सन्तुष्टवरदो भवतां। यस्यर्थे क्रियते होमः तस्यान्ते प्रयस्तमे चतुर्वर्गं भवति यजमानानां वरदो मङ्गलं भवतां। पूर्वे रखन्तु गोविन्दं अग्नि जागरुडध्वजप्राह दक्षिणे पातु नारसिंह पश्चिमे वायु वायुदेवता उत्तरधनो पातु वैशान्येश्वरोर्धितामह पातु अधोदन्त विभूषा एवं दशदिशो रक्ष्य रक्षन्तु देवतागणा रक्षां तत्कर्मं स एव निष्फलार्भवेत्। रक्ष्यहनो वलकहनो रक्ष्यहनो वैष्णवान् रक्ष्यहनो वैष्णवान्। गणपतये रक्षासूत्रम् उपनयामि, विष्णवे रक्षासूत्रम् उपनयामि, ब्रह्मणे रक्षासूत्रम् उपनयामि, विष्णवे रुद्राय उपनयामि। येन वध्वा बलिराजां दानवेन्द्रो महासुरम्।